श्रीगणेशाय नमः। अथ श्री मंगलकवचं विनियोगः। अस्य श्री अंगारकवचस्तोत्रमन्त्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः। अंगारको देवता भौमप्रीत्यर्थं पाठे विनियोगः। ध्यान रक्तांबरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत धरासुतः शक्तिधरश्च शूले सदा मम स्याद्वरदः प्रशान्तः। अंगारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवो रक्तांबरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धराशुतः। जानुजङ्गे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अंगारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवो रक्तांबरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धराशुतः। जानुजङ्गे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अंगारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवो रक्तांबरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धराशुतः। जानुजङ्गे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अंगारकः शिरो रक्षेन् मुखं वैधरणीसुतः
स्रवो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे ग्रहराजश्च मुखं चैव धराशुतः जानुजङ्गे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः अङ्गारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे ग्रहराजश्च मुखं चैव धराशुतः जानुजङ्गे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः अङ्गारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे ग्रहराजश्च मुखं चैव धराशुतः जानुजङ्गे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः अङ्गारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे ग्रहराजश्च मुखं चैव धराशुतः जानुजङ्गे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं
भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अङ्गारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवोरक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नाशां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे गृहराजश्च मुखं चैव धराशुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अङ्गारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवोरक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नाशां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे गृहराजश्च मुखं चैव धराशुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अङ्गारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवोरक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नाशां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे गृहराजश्च मुखं चैव धराशुतः जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अङ्गारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवोरक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नाशां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च
हृदयं पातु रोहितः कटिं मे गृहराजश्च मुखं चैव धराशुतः जानुजङ्गे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः अङ्गारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नाशां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे गृहराजश्च मुखं चैव धराशुतः जानुजङ्गे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः अङ्गारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नाशां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे गृहराजश्च मुखं चैव धराशुतः जानुजङ्गे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः अङ्गारकः शिरो रक्षेन् मुखं वैधरणीसुतः स्रवो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नाशां शक्तिधरः पातु मुखं मे रक्तलोचनः भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः कटिं मे गृहराजश्च मुखं चैव धराशुतः जानुजङ्गे कुजः पातु पादौ भक्तप्रियः सदा सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः य इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च
सत्यमेतन्न संशयः। अङ्गारकः शिरो रक्षेन् मुखं वैधरणीसुतः। स्रवो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नाशां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धराशुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुनिवारणं। भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां। सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं। भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं। रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अङ्गारकः शिरो रक्षेन् मुखं वैधरणीसुतः। स्रवो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नाशां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धराशुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुनिवारणं। भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां। सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं। भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं। रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अङ्गारकः शिरो रक्षेन् मुखं वैधरणीसुतः। स्रवो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नाशां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धराशुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वाण्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। य इदं कवचं दिव्यं सर्वशत्रुनिवारणं। भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदां। सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं। भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं। रोगबन्धविमोक्षं च सत्यमेतन्न संशयः।